सर्वेश्वर सः विषये अपि सम्यक् जातः। सर्वेश्वर किम्? विषये अपि सम्यक् जातः यः। आम् आम् आरम्भे किञ्चित् हा सम्यक् नासीत्। अस्तु, अधुना आरम्भं करोमि। आम् नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। नमः पुरस्तादथ पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा। अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः। अत्र चतुर्विंशतितमः श्लोकः। तत्र तृतीयं नाम तस्मिन् श्लोके नाम्नः संख्या 97, 97th नेम् आफ् विष्णु। अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वाधिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः इति श्लोकः। तत्र तृतीयं नाम सिद्धः सिद्धिः इत्यादि। गतदिने सर्वेश्वरः इति विषये चर्चितम् आसीत्। सर्वेषाम् ईश्वरः सर्वेश्वरः इत्यपि चिन्तयितुं शक्यते, अथवा सर्वस्य ईश्वरः सर्वे तत्र षष्ठी तत्पुरुषसमासः इति चिन्तयामि। सभी का ईश्वर, सबका ईश्वर। तर्हि एतद्विषये बहु किमपि चिन्तितम् आसीत्। यथा सर्वं नाम किम् इति, सब कुछ मतलब क्या है, क्या क्या सब कुछ है। अस्मिन् क्षणे विद्यमाने सर्वम इति, इस क्षण में जो है उसमें सब कुछ। अथवा अस्मिन् क्षणे अग्रिमक्षणे गतक्षणे च यत् विद्यमानं तत्सर्वं तस्य सर्वस्य ईश्वरः इत्यपि। अथवा एवमपि स्वीकर्तुं शक्यते, मह्यं यद्यद् दृश्यते, मुझे जो दिखता है तत्सर्वम् इति। अथवा मह्यम यद्यत् ज्ञायते, मुझे जो ज्ञात होता है तत्सर्वम् इति। मह्यम यद्यत् ज्ञायते तत्सर्वम् इति स्वीकर्तुं शक्यते। पुनः सर्वम् इत्युक्ते ब्रह्माण्डे सर्वम् इति, अथवा पिण्डाण्डे सर्वं, पिण्डाण्डं शरीरं, शरीरे सर्वम् इति। शरीर में सब कुछ, ब्रह्मांड में सब कुछ। अथवा तत्र मनुष्येषु मनुष्याः इति सर्वः, सर्वे इति स्वीकुर्मः चेत्, अथवा मनुष्याः पशवः इति, जीवजन्तवः इति सर्वे इति स्वीकर्तुं शक्नुमः। अथवा यद्यद् अस्ति विद्यमानेषु सर्वम् इति, अथवा विद्यमानम् अविद्यमानं ज्ञायमानं न ज्ञायमानं, अथवा न यत् ज्ञायते यत् न ज्ञायते, जो जान सकते हैं जो नहीं जान सकते, वो सब कुछ। एवं चिन्तयामः चेत् सर्वम् इति शब्देन एतत् सर्वं स्वीकुर्मः चेत् सर्वस्य ईश्वरः कः? सर्वेश्वरः, सर्वस्य सर्वेषां स्वामी सर्वेश्वरः इति चिन्तितं। पुनः तत्र सर्वेषाम् ईश्वरः एकः भवति वा अनेके भवन्ति वा? यथा पृथिव्यां सप्त महाद्वीपाः सन्ति, 7 महाद्वीपः, तत्र बहवः बहूनि राष्ट्राणि सन्ति, बहवः राष्ट्रध्वजाः सन्ति, बहवः नियमाः सन्ति। तत्र एतत् सर्वम् एकेन चलति वा अनेकैः चलति वा? अनेकैः चलति।
तर्हि इदं ब्रह्माण्डमपि अनेकैः चलति खलु इति अपि प्रश्नः यदि भवति, तर्हि एतस्य शरीरस्यापि उदाहरणं स्वीकृतं। यथा हार्ट् चलनार्थं किञ्चित् अन्यत् शक्तिः अस्ति। रक्तादीनां जीवनं भवितुं किञ्चित् अन्यत् शक्तिः कार्यं करोति। इत्युक्ते शरीरे एव बहुविधकार्याणि भवन्ति। तदर्थं विविध भिन्नभिन्नशक्तयः यद्यपि सन्ति, तथापि तत्र शरीरे एकः आत्मा अहम् एतस्य नियन्ता इति यथा अनुभवः अस्ति, तथैव अ, एतस्य सम्पूर्णजगतः अपि एकः सर्वभूतात्मा इति। सर्वभूतात्मा, सभी भूतों के आत्मा इति एकः अस्ति। स एकः स यश्चायं पुरुषे यश्चासावादित्ये स एकः इति वेदमन्त्रेषु आगच्छति। जो इस पुरुष में है, यह ये तस्मिन् पुरुषे अस्ति। यश्च असौ आदित्ये, जो आदित्य में भी है, स एकः, वो एक ही है। एवं तत्र अ, उच्यते। पुनः सर्वेश्वरः कः भवितुमर्हति? कौन सर्वेश्वर हो सकता है? कोई एक, यथा सर्वम् इति भवति चेत् तन्मध्ये अ, अधुना जगति एकस्मिन् गृहे, एक घर में 100 लोग हैं। 100 लोग हैं, से 100 जनाः सन्ति एकस्मिन् गृहे। तत्र 100 जनेषु 99 जनानाम् ईश्वरः एकः शतमः। शतमः इति, जो 100 अंतिम जो आदमी है, वो सारे 99 लोगों का ईश्वर है, ऐसा चिंतन करते हैं। सः ईश्वरः इति, 99 जनानाम् ईश्वरः सः एकः इति। एवमस्ति वा इति प्रश्नः। सर्वेश्वर ऐसा है क्या? यथा ईश्वर माने कोई एक है, कोई और एक है। जैसे घर में 100 लोग होते हैं, उसमें ही एक सदस्य है, एकः सदस्यः अस्ति इति। तथा जगतः ईश्वरः अस्ति वा? वैसा है क्या ईश्वर? सर्वेश्वरः नाम कश्चन भिन्नः अस्ति वा इत्यपि चिन्तितम् आसीत्। तर्हि भिन्नः अस्ति चेत् सः, तस्य किञ्चित् लिमिटेशन्स् भवति खलु। सः यदि भिन्नः अस्ति, वो सब कुछ नहीं है। स एव सर्वः नास्ति, वही सब कुछ नहीं है। वह केवल एक ही है, 100 में से एक। वो सब कुछ नहीं है, वो केवल एक है, कुछ ही है वो। एवम् अस्ति वा परमात्मनः विषये? तर्हि यः सर्वेश्वरः, सः एतादृशः अस्ति वा? ऐसे सर्वेश्वर है या कैसे सर्वेश्वर है? तर्हि तत्र उच्यते स एव सर्वः इति। वही सब कुछ है। इत्युक्ते 100 लोग, घर में जो 100 लोग हैं, वो 100 लोग अलग अलग नहीं है, एक ही है। एक है एव शतः अस्ति, एक ही 100 है। हाँ, इत्युक्ते अ, अ, तद्विषये स्टेडियम् इति उदाहरणं स्वीकृतमासीत्। यथा उदाहरणार्थम् अस्माकं मोबैल् स्क्रीन् इति स्वीकुर्मः। मोबैल् स्क्रीन् मध्ये एल्ईडी स्क्रीन् भवति, टीवी स्क्रीन् इत्यपि स्वीकर्तुं शक्यते। टीवी स्क्रीन् आधुनिक काले एतत् उदाहरणं बहु सम्यक् भवितुम् अर्हति। टीवी स्क्रीन् मध्ये इण्डिविजुवलि तत्र मुख्यतया लक्षशः एलईडी बल्ब सन्ति। एलईडी बल्ब्स, एलईडी लाइट्स हैं, लाखों एलईडी लाइट्स। एकस्मिन् मिलीमीटर मध्ये
तत्र बहु तत्र शताधिक एल्ईडी लैट् भवन्ति, अथवा एकस्मिन् सेण्टिमीटर् मध्ये सहस्राधिक एल्ईडी लैट्स् भवन्ति। तत्र मुख्यतया वर्णत्रयं भवति, 3 वर्ण होते हैं। 3 वर्णों से लक्षशः एल्ईडी लैट्स् सन्ति। यदि अहं टीवी मध्ये एकम् इमेज् इति चिन्तयामि, एक इमेज् मैं डिस्प्ले कर रहा हूँ, तत्र मनुष्यस्य चित्रमस्ति इति। अहं मनुष्यस्य चित्रम्, इदम् एकं मनुष्यस्य चित्रम् इति वदामि। हम्म? तत् कथं भवति, वो कैसे होता है एकं मनुष्यस्य चित्रम् इति? तत्र सर्वेषाम् एलईडी लाइट्स मिलित्वा यत् चित्रं निर्माति, सब कुछ मिलकर जो चित्र बना रहा है उसी को एक मान रहे हैं। यदि अहं सर्वम् इति यदि न चिन्तयामि, प्रत्येकम् इति चिन्तयामि, प्रत्येक प्रत्येक में निकाल कर अलग अलग तरीके से वो एलईडी लाइट्स को जलाऊं एक ही लाइन में। अत्र टीवी मध्ये यथा अ, एक स्क्वायर फीट मध्ये यथा भवति, स्क्वायर फीट में जितने एलईडी लाइट्स बनकर एक चित्र जैसे बनाता है, सभी एलईडी लाइट सर्वं मिलित्वा एकम् अस्ति इति चिन्तयामः चेत् एकं चित्रं तत्र अस्ति इति। परिणामः अपि एकः, सर्वपरिणामस्य एकः परिणामः भवति एकं चित्रम् इति, एक बहुत अच्छा चित्र। यदि सर्वम् इति त्यक्त्वा एकैकम् एलईडी लाइट निष्कास्य निकाल कर अलग अलग जगह जलाऊं तो वही एलईडी लाइट तो वैसे ही जल रहा है, तथैव ज्वलति। किंतु तदा कथं भवति, तदा किमपि चित्रं निर्मितं भवति वा, कोई चित्र बनता है क्या? ज्ञायते वा किं वदामि इति? आम् तर्हि चित्रं न भवति खलु। चित्रं न भवति इत्युक्ते सर्वम् एकम् इति। तथैव परमात्मा इति यथा चित्रं केन भवति इति चिन्तयामः, चित्रस्य ईश्वरः कः इति चिन्तयामः चेत् उस चित्र का ईश्वर कौन है, ऐसे चिंतन करते हैं तो कोई एक तत्र एक 20 लक्ष एलईडी लाइट्स् सन्ति। तत्र 20 लक्ष एलईडी लाइट्स् मध्ये किमपि एकम् एलईडी लाइट ईश्वरः अस्ति वा तस्य चित्रस्य? उस चित्र को बनाने वाला कोई एक एलईडी है क्या? उस चित्र का, उस बड़े चित्र का ईश्वर कोई एक एलईडी है क्या? एक तो न भवति खलु, सर्वं एकः मिलित्वा। तु ईश्वरः न भवति। यथा एकस्मिन् गृहे 100 जनेषु एकः ईश्वरः इति यथा भवति, तथा भवति वा इति चेत् तथा तु नास्ति। तत्र सर्वविधतया तत्र सर्वं मिलित्वा सर्वमपि कार्यं किञ्चित् करोति, सर्वेषामपि तत् चित्रे योगदानमस्ति, उस बड़े चित्र में योगदान है। तथैव सर्वेश्वरः इति, यः सर्वः स एव सर्वेश्वरः, जो सब कुछ है वही सर्वेश्वर हो सकता है इति। एवं तत्र भगवद्गीतायामपि तत्र नमोस्तुते सर्वत एव सर्वा, तुम्हें हर तरह के हर तरीके से, हर जगह से, हर प्रकार से नमस्कार हे सर्वा, तुम सब कुछ हो, सर्व अस्ति। अथवा मत्तः सर्वं प्रवर्तते, मुझसे ही सब कुछ प्रवर्तित होता है, सर्वं मत्तः प्रवर्तते इत्येवं तत्र भगवद्गीता वचनं स्मरामि। पुनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति, जो मुझे सब जगह देखता है और सब कुछ मुझ में देखता है इति। यथा स्टेडियम मध्ये यत् या ध्वनिः भवति, अथवा लक्षशः जनाः किमपि एकं राष्ट्रगीतं वदन्ति अथवा किमपि एकं गीतं वदन्ति, तदा सः कण्ठध्वनिः यः अस्ति, स्टेडियम मध्ये विद्यमानध्वनिः इति एकरूपेण अस्माकम् अनुभवः भवति। वो एक है, एकध्वनिः इति,
सर्वेषां मिलित्वा एक ध्वनि, एक ही ध्वनि निकल रहा है सभी का, किंतु सर्वं मिलित्वा तस्य महत् स्वरूपं तत्र जायते, बहुत ही बड़ा रूप हो रहा है। एतत् सर्वम् एकम् इति यदि चिन्तयामः तर्हि तत् केन भवति, वो किससे हो रहा है, किसके द्वारा, कोई एक व्यक्ति से हो रहा है क्या उतना बड़ा आवाज, एक एक को मिलकर सबसे हो रहा है, सर्वैः भवति इति। तथैव इदं यत्किमपि अस्ति तत्सर्वं केन चलति इति प्रश्नः चेत् एकेन चलति इति नास्ति। एकेन सर्वं कथं चलति, एक ही केवल से सब कुछ कैसे चल सकता है, कुछ से सब कुछ कैसे चल सकता है। परमात्मा कुछ ही है। हाँ? सृष्टि में विद्यमान, इस पृथ्वी में जगत में विद्यमान 10 पदार्थों में से परमात्मा ऐसे एक सिंगल पदार्थ है, अलग पदार्थ है सबसे। तो तत्र किमपि लिमिटेशन्स् भवति तस्य, तर्हि अनलिमिटेड सर्वं सः चालयति इति भवितव्यं चेत् स एव सर्वः इति भवितव्यम् अस्ति इति मम बुद्धौ आगतं विषयं वदामि। पुनः शास्त्रीयग्रन्थान् भगवद्गीतादीन् पठामः चेत् तद्विरुद्धं किमपि चिन्तयन् अस्मि इति न भासते। यदि किमपि विरुद्धं चिन्तयामि तर्हि तद्विषये वक्तव्यं, चिन्तनीयम्, अथवा भवद्भिः वक्तव्यं भवति। यदि किमपि विरुद्धं, शास्त्रविरुद्धं चिन्तयामि, मम बुद्धौ आगतं सर्वः एव सर्वं कर्तुं शक्नोति, सब कुछ ही सब कुछ कर सकता है, कुछ और कुछ ही सब कुछ नहीं कर सकता। तर्हि सः परमात्मा इति यः अस्ति सः किंचित नास्ति, कुछ नहीं है, वो सब कुछ है, एवं सः सर्वः अस्ति इति। तत्र किं, नमोऽस्त्वन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः इत्यत्रापि सहस्र सहस्र इति किमर्थम् उच्यते इत्युक्ते हजारों आंखें, हजारों बाहों, हजारों नेत्र, हजारों इत्येतत् सर्वं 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 सर्वम् इति सहस्र सहस्र इति चेत् तदेव मिलित्वा इति, यथा लाखों लोग स्टेडियम में गूंज रहे थे, लाखों लोग, सहस्र सहस्र इति वदामः, सर्वं एतस्यैव तत्र ऐश्वर्येण भवति इति, इसी के ऐश्वर्य से होता है। एवं सर्वेश्वरः इति विषये चिन्तितमासीत्। सिद्धः, सिद्धिः इति, सिद्धः इत्युक्ते प्रूव्ड् इत्यर्थः। निष्पन्नरूपत्वात् सिद्धः, निष्पन्न रूपत्वात् वो सिद्ध है, प्रूव्ड है। तस्य परमात्मा अस्ति इत्यत्र किं प्रूफ अस्ति, तत् भवान् प्रूफ कथं, केन स्वीकरोति, वो प्रूफ, प्रूफ भी कहाँ से मिलता है, और प्रूफ को ही तुम क्यों चाहते, किमर्थम भवान प्रूफ इच्छति, आप क्यों प्रूफ चाहते हो। परमात्मा अस्ति इत्यत्र प्रूफ किमर्थम आवश्यकं वदतु, भवती वदतु, प्रूफ क्यों चाहिए। यदि विश्वास आगच्छति खलु, श्रद्धा आगच्छति, यदि सन्तोषः तदेव भवति। किम इत्युक्ते तदेव प्रूफ किमर्थम् अपेक्षते, अथवा केन द्वारा भवान् इच्छति, कौन प्रूफ चाह रहा है। आत्मा अस्ति इत्यत्र प्रूफ कः करोति, प्रूफ कः इच्छति,
अथवा एतद् भवतु प्रूफ् बुद्धि इत्युक्ते इच्छति खलु हम्म, आत्मा न हम्म, इच्छति बुद्धि इच्छति प्रूफ् बुद्धि बुद्धि अस्ति इत्यत्र किं प्रूफ्? ते बुद्धिः अस्ति इत्युक्ते सा चिन्तनं करोति सर्वं मन बुद्धि संकल्प विकल्प निश्चयात्मक सर्वं सर्वं करोति अ, अतः सा एव प्रूफ इच्छति आत्मा तो न इच्छति आत्मा तो स्वयं सिद्ध अस्ति सिद्धः इत्युक्ते वयं प्रयोगं कुर्मः, भोजनं सिद्धं, भोजन सिद्ध हो गया, अहम गंतुम सिद्धः, मैं जाने के लिए सिद्ध हूँ, रेडी हूँ, आई एम रेडी इति एवम् अर्थः अस्ति सिद्धः इति शब्दस्य। आम् प्रयोगम् एवं कुर्मः, तर्हि एषः किमर्थं सिद्धः, ये किस लिए रेडी है, मतलब क्या? अस्तु, दूरवाणी आगच्छति। किं ज्ञातुं सः सिद्ध तत्र आगच्छति खलु भगवद्गीतायां ज्ञानं ज्ञेयं सर्वं सः एव अस्ति ज्ञातुं यद् अस्ति तत्सर्वं सः एव अस्ति ईश्वर एव अस्ति क्षेत्रज्ञ मध्ये अपि आगच्छति खलु इत्युक्ते सिद्ध इति शब्दः वयं प्रसिद्धतया रेडी इत्यर्थे प्रयोगं कुर्वन्तः स्मः। यथा भोजनं सिद्धं, अहं सिद्धः अस्मि, गन्तुं सिद्धः अस्ति, जाने के लिए सिद्ध हूँ, अथवा एतद् वाहनं चालयितुं सिद्धमस्ति, ये वाहन चलाने के लिए रेडी है, अथवा एतेन वाहनेन अथवा एतया व्यवस्थया कोऽपि क्लेशः न भवति इति सिद्धमस्ति, इस व्यवस्था से कोई क्लेश नहीं हो सकता, ऐसे सिद्ध हो गया है, इसीलिए इस व्यवस्था को हम अप्लाई करते हैं एवं, अथवा इत्युक्ते एतेन नियमेन इत्युक्ते परीक्षणं कृतवन्तः अस्ति परीक्षणं कृतं पुनः हा, सर्वान्तिमसत्यम् इति आम् सर्वविधतया दृष्ट्वा अन्तिमं निर्णयं कृतम् अस्ति, एतदेव सिद्धमस्ति इति। हम्म, हम्म, सिद्धः। पुनः एतद्विषये अन्यत् किम्? सिद्धपुरुष एवम् अपि ह? वदन्ति ओ सिद्धपुरुषः इत्युक्ते एवमपि वदन्ति खलु हम्म, तस्य सिद्धक्षेत्र सिद्धक्षेत्र भवन्ति सिद्धपुरुष भवन्ति हम्म, एवं तर्हि तत्र किम् उच्यते, साधनं साधनं साधकः साध्यं साधनं साधकः साध्यम् इति त्रयं भवति, साधकः साध्यं साधनम् इति, अनन्तरं सिद्धम् इति भवति, साध्यं साधकः साधनं सिद्धम् इति। एतद्विषये श्वः चर्चां कुर्मः, अत्र समापयामि। आम् श्रीकृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु। धन्यवादः